व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः। एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य तृतीयपादस्य विचारः चलति। अद्य विभाषा सुपो बहु पुरस्तात्तु अव्ययसर्वनाम्नामकः प्राक्टेः कस्य च दः इत्येतेषां सूत्राणां व्याख्यानं वर्तते। विभाषा सुपो बहु पुरस्तात्तु इति सूत्र विषये काशिकाकारः वदति, ईषद समाप्ति विशिष्टेर्थे वर्तमानात् सुबन्तात् विभाषा बहुज प्रत्ययः भवति, स तु पुरस्तादे भवति न तु परतः। चित्करणम् अन्तोदात्तार्थम् ईषद समाप्तः पटुः बहुपटुः, मृदु बहुमृदुः, बहुगूढ़ः द्राक्षः। विभाषा वचनान् कल्पादयोऽपि भवन्ति। सुग्रहणम् एतदर्थमेव कृतं वर्तते, तिङन्तात् न भवेत्। तात्पर्यं किमस्ति? एतदपि सूत्रं यस्मिन् अर्थे ईषदसमाप्तो कल्पद्देशदेशीयरः इति सूत्रं प्रत्ययं विदधाति, तस्मिन्नेव अर्थे वर्तमानात् सुबन्तात् विकल्पेन बहुज प्रत्ययस्य विधानं करोति इदं सूत्रं। स च बहुज प्रत्ययः न प्रकृतेः परः भवति अपितु पुरस्तात् भवति इति स्वयं सूत्रकारः सूचितवान् पुरस्तात्तु इति वचनेन। अत्र प्रत्ययाः ये सन्ति ते सामान्य रूपेण सर्वे प्रत्ययाः प्रकृतेः परे भवन्ति, यतो हि परश्च इति सूत्रं वर्तते तद्व्यवस्थया। किन्तु अयं बहुज प्रत्ययः प्रकृतेः पूर्वं भवति पुरस्तात्तु इति निर्देशात् सूत्रे। अथ च मित प्रत्ययः अन्त्यात् अचः परः भवति, मित्योन्त्यात् परः इति सूत्रव्यवस्थया। एवं प्रत्ययाणां स्वरूपं वर्तते। आधिक्येन सर्वे प्रत्ययाः अधिकाः प्रत्ययाः परे भवन्ति परश्च इति सूत्रस्य व्यवस्थया। बहुज प्रत्ययः पुरस्तात् सूत्रेव कथनात् प्रकृतेः पूर्वं भवति। अथ च मित प्रत्ययः यः वर्तते सः अन्त्यात् अचः परः भवति। एवं कश्चन एवं भूतः प्रत्ययः स्यात्, स कुत्र भवेत्? यथा टित् प्रत्ययः, कित् प्रत्ययः किमाद्यन्तो टकितो इति सूत्रसहकारेण यत्तद्व्यवस्थया ते आदौ अन्ते वा स्युः, तदा उच्यते यत् आद्यन्तो टकितो इति एतौ प्रयोगौ एतत् सूत्रं यद् वर्तते तत् सूत्रं केवलम् आगम विषये प्रवर्तते, सर्वत्र तस्य प्रवृत्तिर्न भवति। मित्योन्त्यात् परः इति सूत्रं प्रत्यय विषये भी प्रवर्तते, आगम विषये भी प्रवर्तते इति एतस्य व्यापकं स्वरूपं वर्तते इति कृत्वा प्रत्ययानां तत्र स्वरूपत्रयं तिष्ठति अनया रीत्या।
अतएव अत्र चित्करणं किमर्थं कृतं वर्तते अन्तोदात्तार्थं चिता इति सूत्रं वर्तते स बहुज प्रत्ययान्तं शब्दं तत्र अन्तोदात्तं करोति यदा अत्र बहुपटु ईषद् असमाप्तः पटु बहुपटु इति शब्दः सिद्ध्यति अत्र अन्त्यः भवति बहुपटु इत्यत्र टु घटकः उकारः सः उदात्तः भवति एवं बहुमृदु इत्यत्रापि बहुगूढः द्राक्षा इत्यत्रापि ज्ञातव्यं वर्तते अत्र विभाषा कथनात् पक्षे कल्पादयः भवन्ति अर्थात् कल्प प्रत्ययः देश प्रत्ययः देशीय प्रत्ययः यथा पूर्वमेव उक्तम् अत्र सुग्रहणम् एतदेव तस्य सुग्रहणस्य प्रयोजनं यत् अयं बहुज प्रत्ययः तिङन्तात् न भवतु इति सूचना वर्तते अत्र भाष्यकारः कीदृशम् एतत् सूत्रं व्याख्याति वयं पश्यामस्तावत् भाष्यकारः पूर्वमेव प्रश्नं विदधाति विभाषा ग्रहणं किमर्थम् उत्तरं भवति विभाषा बहुज यथा स्यात् अर्थात् बहुज प्रत्ययः वैकल्पिकः भवेत् तेन किं स्यात् बहुचा मुक्ते वाक्यमपि यथा स्यात् यदा बहुज प्रत्ययः न भवति तर्हि पक्षे केवलं वाक्यं भवति उच्यते एतत् प्रयोजनम् एतस्य नास्ति कथमिति प्रकृता महाभिभाषा तया वाक्यमपि भविष्यति अत्र एषा महाभिभाषा प्रकृता वर्तते यस्य विभाषा शब्दस्य सर्वत्र संबंधः वर्तते इति महाभिभाषा तो तया एव वाक्यमपि भविष्यति या सर्वत्र प्रवर्तते प्रत्यय विषये समर्थानां प्रथमाद्वा इति सूत्रं वर्तते वा इत्यस्य सर्वत्र प्रयोगः वर्तते सर्वत्र अनुवृत्ति जायते सा एव महाभिभाषात्वेन कथ्यते इदं तर्हि प्रयोजनं कल्पादयोऽपि यथा स्युः तो भवतुनाम् एतत् प्रयोजनं पक्षे कल्पादयः प्रत्ययः सन्तु एतदर्थम् अत्र विभाषा शब्दः अत्र कृतः वर्तते उच्यते एतदपि नास्ति प्रयोजनं बहुजपि उच्यते कल्पादयोऽपि तद् उभयं वचनात् भविष्यति प्रत्ययः कथ्यते कल्पादयः कथ्यन्ते तत्र तेऽपि भविष्यन्ति स्वतः एव उच्यते नैवं शक्यं कथं न शक्यम् अक्रियमाणे विभाषाग्रहणे अनवकाशः बहुच कल्पादीन् बाधेत कारणमस्ति यत् अत्र बहुच प्रत्ययः यदा सामान्यरूपेण भवति तथा तत्र कल्पादि प्रत्ययाः अपि प्राप्ताः भवन्ति बहुच प्रत्ययः अपि प्राप्तः भवति तो सः यदा कश्चन अत्र वचनादिकं न क्रियते तर्हि कल्पादि प्रत्ययान् बाधित्वा अत्र बहुच प्रत्ययः एव स्यात् कल्पादयः न स्युः इति कृत्वा अत्र विभाषाग्रहणं क्रियते अतएव अत्र भाष्यकारः कथयति अक्रियमाणे विभाषाग्रहणे अनवकाशः बहुच कल्पादीन् बाधेत कल्पादयः अनवकाशात् ते वचनात् भविष्यन्ति उच्यते कल्पादयः अपि अनवकाशः वर्तन्ते ते वचनात् भविष्यन्ति उच्यते सावकाशः कल्पादयः सब कल्पादयः सावकाशः वर्तन्ते क्व अवकाशः उच्यते तिङन्तानि अवकाशः तिङन्त पदानि अवकाशः भवन्ति अथ सुग्रहणं किमर्थं तो सुबन्तात् उत्पत्ति यथा स्यात् अतएव सुबन्त इति कथनं वर्तते प्रातिपदिकात् न भवेत् इति कथनस्य आशयः तदा उच्यते एतदपि प्रयोजनं नास्ति एतद् नैतदस्ति प्रयोजनं नास्त्यत्र विशेषः सुबन्तात् उत्पत्तौ सत्यां प्रातिपदिकात् वा अत्र कश्चन विशेषः नास्ति सुबन्तात् वा प्रत्योत्पत्ति भवतु सुबन्तात् वा उत्पत्तिर्भवतु प्रातिपदिकात् भवतु सुबन्तात् वा भवतु अत्र कश्चन विशेषः नास्ति यद्येव इहापि नार्थः सुग्रहणेन सुप आत्मनः क्यच अत्रापि सुग्रहणस्य प्रयोजनं नास्ति इहापि नास्ति विशेषः सुबन्तादुत्पत्तौ सत्यां प्रातिपदिकात् वा अत्रापि तथैव स्यात् का आवश्यकता वर्तते विभाषा सुपः आत्मनः क्यच इत्यत्र सुप् कथनस्य प्रातिपदिकस्य अधिकारः वर्तते प्रातिपदिकात् भवेयुः अयमस्ति विशेषः उच्यते तत्र विशेषः वर्तते सुबन्तात् उत्पत्तौ सत्यां पदसंज्ञा सिद्धा भवति यदा सुबन्तात् प्रत्योत्पत्तिर्भवति तदा पदसंज्ञा सिद्धा भवति प्रातिपदिकात् उत्पत्तौ सत्यां पदसंज्ञा न प्राप्नोति उच्यते ननु च
प्रातिपदिकौ सत्यां पदसंज्ञा सिद्धा कथम आरभ्यते न के इति सूत्रं वर्तते। तो न के इति सूत्रं तत्र पदसंज्ञां विधास्यति। तच्च अवश्यं वक्तव्यं वर्तते। सुबन्तात् उत्पत्तौ सत्यां नियमार्थं भवति। तदेव प्रातिपदिकात् उत्तौ सत्यां विध्यर्थं भविष्यति। न के इति सूत्रं यः वर्तते सः सुबन्तात् तदितोत्पत्तौ नियमार्थं भवति। एवं यदा प्रातिपदिकात् सुबुत्पत्ति मन्यते तदा विध्यर्थं भवति। अतः एतत् सूत्रम् अत्र वर्तते यत् सूत्रम् अत्र पदसंज्ञां विधास्यति। तदा उच्यते इदं तर्हि प्रयोजनं सुबन्तात् उत्पत्तिर्यथा स्यात् तिङन्तात् मा भूत्। सुबन्तात् प्रत्योत्पत्तिर्यथा स्यात् तिङन्तात् मा भूत् इति यत्र एतत् प्रयोजनं जायते। उच्यते एतदपि नास्ति प्रयोजनं। ज्ञाप् प्रातिपदिकात् इति वर्तते। अतः तस्य अधिकारात् तत् सिद्ध्यति। अत्र एतद् विषये नास्त्यत्र विशेषः इति आदाय अथ शुभग्रहणं किमर्थम् इति प्रतीकमादाय अत्र कैयटः व्याख्याति। सुबन्तस्य प्रियकुत्सनादौ वर्तमानात् अर्थलभ्यं सुबन्तत्वम् इति मत्वा अत्र प्रश्नः वर्तते। प्रातिकान् मा भूत् इत्यस्य किं तात्पर्यं वर्तते। अन्वय व्यतिरेकाभ्यां प्रकृति प्रत्ययानाम् इह शास्त्रे अर्थवत्ता परिकल्पनात्। अर्थात प्रकृति प्रत्यय समुदायः एव अर्थवान् भवति। केवलं प्रातिपदिकम् अर्थवान् न भवति। तो प्रातिपदिकमपि स्वार्थादि पंचके प्रवर्तमानं प्रियकुत्सनादिषु प्रवर्तते इति ततोपि प्रत्यय प्रसंगः इति भावः। क्योंकि यतो हि प्रातिपदिकमपि स्वार्थ त्रिविलिंग संख्या कारक एतानि पंच प्रातिपदिकार्थानि भवन्ति इति कृत्वा तान् आदाय प्रियकुत्सनादिस्तस्य प्रवृत्तिः भवति। ततो प्रत्यय प्रसंगः इति भवितुमर्हेत् इत्याशयमादाय अयं विचारः अत्र दत्तः वर्तते। भाष्यकारः यत् नास्त्यत्र विशेषः इत्यनेन यत् एतस्य विषये कथयति नास्त्यत्र विशेषः। तो नास्त्यत्र विशेषः इति कथनस्य तात्पर्यं किमस्ति इति विषये अत्र कैयटः व्याख्याति। ननु सुबन्तात् उत्पत्तौ सत्यां बहुसेचः इत्यादि पदादो इति षत्व प्रतिषेधः प्राप्सिध्यति। प्रातिपदिकात् उत्पत्तौ तो षत्व प्रसंगः उच्यते। अत्र दोषः नास्ति। सुबन्तात् उत्पत्तौ अवश्यं पदसंज्ञा निबन्धन कुत्वादि निषेधार्थः यत्नः करणीयः। बहुच पूर्वस्य लुमता लुप्ते पदादि विधौ प्रत्यय लक्षणम् इति तन्नियमार्थं पदादि विधौ एव न पदान्त विधौ इति तत्र विचारः सिद्ध्यति। एवञ्च प्रातिपदिकात् उत्पत्तौ यत्नः करिष्यते सात् पदाद्योः बहुचश्चेति अतएव तुल्य न्यायतया सुपात्मनः इत्यत्र शुभग्रहणस्य अत्र आक्षेपः भवति इति कैयटः एव रूपेण एतस्य व्याख्यानं विदधाति। अतः उत्तरं पठति इति धिया अत्र वार्तिककारः वार्तिकं पठति। बहुचि सुग्रहणात् पूर्वत्र तिङो विधानम्। बहुचि सुग्रहण क्रियते पूर्वत्र तिङो वितुङः विधिर् यथा विज्ञायते। पूर्वतना एतस्मात् सूत्रात् प्राक् तिङन्तादपि विधि भवति इति विज्ञापनार्थं विभाषा शुभ बहुच पुरस्तात् तु इति सूत्रे सुग्रहणम् आवश्यकं वर्तते। क्व प्रकृतम् अतिशायने तवेष्ठनौ तिङश्च इति सूत्रद्वयम् तत्र पूर्वं खादितम्। एवं एतस्य विषये अत्र कथनं वर्तते। पूर्वत्र तिङो विधिः यथा विज्ञायते तस्य किं तात्पर्यम्। अस्यैव अर्थस्य ज्ञापनार्थं हि सुग्रहणं वर्तते। तेन पूर्वत्र प्रातिपदिकात् तिङन्ताच्च एते कल्पादयः प्रत्ययाः सिद्ध्यन्ति इति तस्य प्रयोजनं वर्तते। अत्रापि भाष्यकारः कथयति नैतदस्ति प्रयोजनं प्रकृतं तिङग्रहणम् अनुवर्तते। क्व प्रकृतम् अतिसारित विष्णु तिङश्च इति। अर्थात सारित विष्णु इत्यस्य तिङग्रहणम् अनुवर्तते एतदर्थम् अत्र भवति। अतः बहुचि सुग्रहणं क्रियते पूर्वत् तिङो विधिः यथा स्यात् इति विज्ञापनं न भवितुमर्हति। तदा उच्यते एवं तर्हि बहुचि सुग्रहणं पूर्वत्र तिङो विधानात् बहुचि सुग्रहणं क्रियते।
बहुशुग्रहणं किमर्थं करते पूर्वत्र पूर्वेषु पूर्वसूत्रेषु तिङन्तादपि प्रत्ययविधानं स्यात् अतः बहुच प्रत्ययः तत्र न भवेत् तिङन्तात् इति कृत्वा अत्र सुग्रहणमित्यस्मिन् सूत्रे कृतं वर्तते। पुनः किं कारणम् इति प्रश्नः उच्यते। पूर्वत्र तिङः विधानात् अर्थात् तिङः विधानात् भवति। पूर्वत्र तिङश्च इत्यनुवर्तते तत् इहापि प्राप्नोति। तदा पुनः प्रश्नः भवति ननु च तिङ्ग्रहणं निवर्तते अत्र तिङ्ग्रहणस्य निवृत्तिर्भवति। उच्यते अवश्यम् उत्तरार्थम् अनुवर्त्यन्ते अव्ययसर्वनामकच् प्राक्टेः। अत्र उत्तरसूत्रं यद् वर्तते तत्र एतस्य तिङन्तपदस्य अनुवृत्तिर्भवति। तो अत्र सुग्रहणात् एव निवृत्तिर्भवति, अन्यथा अत्रापि तिङन्तादपि एतत् प्रत्ययः अयं प्रत्ययः स्यात्। तेन यथा अत्र पचतकिः इति भवति, जल्पतकि इति भवति, तथैव अत्रापि तिङन्तादपि अयं प्रत्ययः तेन बहुपचति बहुजल्पति एवं रूपेण बहुच प्रत्ययः तत्र भवितुमर्हति। यदा शुभग्रहणं क्रियते तदा न भवति। यदि शुभग्रहणं क्रियते स्वरो न सिद्ध्यति। बहुपटवः एवं स्वरः प्रसज्येत, बहुपटव च एष्यते। बहुपटवः अत्र बहुपटवः अत्र किं भवति? अत्र बहुपटवः इत्यत्र यदा बहुज प्रत्ययः क्रियते तदा अन्त्यः स्वरः अत्र प्रसज्येत। औष्यते यत्र बहुपटव इत्यत्र ट घटकः अकारः एव उदात्तः स्यात्, अन्यानुदात्तः स्यात् एतदर्थम् इष्यते। अतएव भाष्यकारः कथयति पठिष्यति आचार्यः अचितः समप्रकृतेर्बहुवचनर्थम्। अर्थात चितः सप्रकृतेः चितः बहुवच सप्रकृतेः चितः इति सूत्रेण अन्तोदात्तता भवति। कथं? बहुच प्रत्ययस्य अच अकच प्रत्ययस्य च विधानात्। अतः एव रूपेण स्वरः अन्तोदात्तः भवति। अतः पटु शब्दस्य घटकः यः उकारः स एव अन्त्यः, तस्यैव तत्र उदात्तता जायते सूत्रेण। अग्रे तावत् वार्तिकग्रन्थः भवति स्वरः प्रातिपदिकत्वात्। सुब्लुक् की सति प्रातिपदिका स्वरः भविष्यति। यदा सुब्लुक् भवति तदा केवलं प्रातिपदिकम् अवशिष्यते। तन्निष्ठात् प्रातिपदिकात्वात् यः स्वरः स स्वरः तत्र भवति। एतद्विषये अत्र कैयटो व्याख्याति। स कथयति बहुच कृते प्रकृति प्रत्यय समुदायार्थवत्वात् समुदायाच्च जशः विधानात् तस्य अप्रत्ययान्तत्वात् प्रातिपदिक संज्ञायां सत्यां पूर्वोत्पन्नायाः विभक्तेः लुकि कृते पटु शब्दस्य उकारस्य उदात्तत्वं भवति। या तु अन्या विभक्ति उत्पद्यते न स प्रकृति प्रकृत्यवयवः इत्यस्य उदात्तत्व अप्रसंग, अर्थात् तस्य उदात्तता न भवति। एवं यदा बहुपटवः इत्यत्र जस् विभक्ति भवति तो जसः सुप्त्वात् जस् घटकः यः अकारः सः अनुदात्तः भवति इति कृत्वा बहुपटवः इत्यत्र वा घटकः अकारः अनुदात्तः भवति, ट घटकः अकारः उदात्तः भवति। तो एवं व्यवस्था तत्र दत्ता वर्तते। ननु समासग्रहणस्य नियमार्थत्वात् प्रकृति प्रत्यय समुदायस्य प्रातिपदिक संज्ञा न प्राप्नोति। उच्यते नैष दोषः अप्रत्यय इति प्रतिषेधः ज्ञापयति। प्रकृति प्रत्यय समुदाय समास ग्रहणेन प्रातिपदिक संज्ञा न निवर्तते। अर्थात प्रातिपदिक संज्ञा निवर्तनमेव भवति। सः तु तिष्ठत्ते प्रातिपदिक संज्ञा तस्मिन् समये सञ्जातः। स च प्रत्ययान्त विषये प्रवर्तते न प्रत्यय विषय इति भावः। एवं च तत्रैव निरूपितम् इति अत्र नागेशोऽपि तथैव व्याख्यातवान्। अत्र पुनः प्रश्नः भवति सूत्रे विभाषा बहु पुरस्तात्तु इत्यत्र तु ग्रहणस्य किं प्रयोजनं वर्तते। अत्र भाष्यकारः कथयति तु ग्रहणं नित्यपूर्वार्थं। तु ग्रहणम् एतदर्थं कृतं वर्तते यत् अयं प्रत्ययः प्रकृतेः पूर्वमेव तिष्ठति, न कदाचित् परे भवति। तु ग्रहणं क्रियते नित्यं पूर्वः यथा स्यात् विभाषा मा भूत्। नित्यं पूर्वः स्यात्, वैकल्पिकः पूर्वत्वं तस्य न भवति। उच्यते एतत् प्रयोजनं न भवितुमर्हति, नैतदस्ति प्रयोजनं। न विभाषा ग्रहणेन पूर्वम् अभिसम्बध्यते। अत्र विभाषा सूत्रे विभाषा ग्रहणेन पूर्वम् अभिसम्बन्धः न भवति।
किन्तर्हि बहुच अभिसंबध्यते, विभाषा बहुच भवति, अर्थात बहुच प्रत्ययस्य अभिसंबंधः जायते, तेन बहुच प्रत्ययात्र विकल्पेन भवति, एकदा भवति एकदा न भवति। यदा च भवति तदा नित्यं पूर्वः भवति। इदं तदा उच्यते इदं तर्हि प्रयोजनं। प्राग उत्पत्तेः यल्लिंगं वचनं च तत् उत्पन्ने प्रत्यय यथा स्यात्, अर्थात यस्मात् सुबन्तात् प्रातिपदिकात् वा तत्र बहुच प्रत्ययस्य विधानं भवति, तस्य शब्दस्य तत्र तस्य या प्रकृति वर्तते, तो प्राग उत्पत्तेः पूर्वं तस्याः प्रकृतेः यल्लिंगं वर्तते यद् वचनं वर्तते, तद् बहुच प्रत्ययस्य विधानेपि तदेव लिंगं तदेव वचनं यथा स्यात्। यथा गुडः द्राक्षा इति एकवचनमेव प्रयोगः भवति, बहु तैलं प्रसन्ना, बहु पयो यवागुः इति इत्यादि तथैव बोध्यम्। उच्यते एतस्य प्रयोजनं नास्ति। कथमिति? स्वार्थिकः अयम्, स्वार्थिकाश्च प्रकृतितः लिंगवचनानि अनुवर्तन्ते। तो स्वार्थिकाः यः प्रकृतयः यः वर्तन्ते ताभ्यः अपि लिंगवचनानि अनुवर्तन्ते। एवं तर्हि सिद्धे सति यत् तु ग्रहणं करोति सूत्रकारः तज्ज्ञापयति आचार्यः स्वार्थिका अतिवर्तन्ते अपि लिंगवचनानि, अर्थात् स्वार्थिका प्रत्यापि लिंगवचनानां तत्र अतिक्रमणं कुर्वन्ति। प्रश्नः भवति एतस्य ज्ञापने किं प्रयोजनं, किमेतस्य ज्ञापने प्रयोजनम्? उच्यते गुडकल्पः द्राक्षाः, तैलकल्पाः प्रसन्नाः, पयस्कल्याः यवागु, कल्पा यवागु। अत्र एतेषां सिद्ध्यर्थम् एतत् आवश्यकं वर्तते। अग्रे तावत् चेत् तमादिभ्यः कल्पादयो विप्रतिषेधेन, तमादिभ्यः कल्पादयः प्रत्ययः भवन्ति विप्रतिषेधेन भवन्ति। उच्यते अत्र कथं विप्रतिषेधः? विप्रतिषेध पदार्थः वर्तते अन्यत्र लब्धावकाशयोः एकस्मिन् युगपत् प्रवृत्तिः तुल्यबल विरोधः। तो अत्र कस्य कुत्र तत्र वर्तते तत्र प्रयोगः। उच्यते तमादीनाम् अवकाशः प्रकर्षस्य वचनम् ईषद समाप्तेः अवचनं पठुतरः पठुतमः इति प्रयोगः वर्तते। कल्पादीनाम् अवकाशः ईषद समाप्तेः वचनं भवति, प्रकर्षस्य अवचनं भवति, पटुकल्पः मृदुकल्पः पटुकल्पतरः मृदुकल्पतरः इत्यादयः प्रत्ययः एवं रूपेण अत्र कथिताः वर्तन्ते विप्रतिषेधेन। तदा उच्यते यद्देवम् ईषद असमाप्तेः प्रकर्षः तमादिः प्रत्ययः प्राप्नोति, प्रकृते च प्रकर्षः इष्यते। तदा उच्यते तामादिरीषत् प्रधानत्वात्, तमादि प्रत्ययः ईषत् प्रधानः भवन्ति इति कृत्वा तादृशः निर्देशः तेन विहितः वर्तते। एवं अत्र प्रश्नः संजातः। उच्यते कस्य च प्रकर्षः अत्र वर्तते? उच्यते प्रकृतेः प्रकर्षः वर्तते। प्रकृति प्रकर्षस्य द्योत्ये अत्र तमप्रत्ययः अत्र प्रत्ययः अत्र भवति। एवं रूपेण एतत् सूत्रस्य व्याख्यानम् अत्र भाष्यकारेण अथ च एतत् सूत्रस्थ भाष्यग्रन्थस्य च काशिकाकारेण उद्योतकारेण सम्यक्तया व्याख्यानं कृतं वर्तते। अधुना वयम् अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इति सूत्रं कस्य च दः इति सूत्रद्वय विषये वयं चर्चां कुर्मः। विभाषा तत्र अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इति सूत्रविषये अत्र काशिकाकारः वदति यत् अत्र तिङ्गश्च इत्यस्यापि अत्र अनुवर्ती वर्तते। तेन अव्ययानां सर्वनाम्नां च प्रागिवीयेषु अर्थेषु अकच् प्रत्ययः भवति, स च अकच् प्रत्ययः टेः प्राग् भवति न तु परतः। कस्य अपवादः वर्तते? अर्थात क प्रत्ययस्य अपवादः भवति। उच्चकैः नीचकैः शनकैः सर्वनाम्नः खल्वपि सर्वनाम्नः अपि भवति, तेन सर्वके इति भवति, विश्वके इति भवति, उभयके इति भवति।
प्रातिपदिका सुपः इति द्वयमपि अत्र अनुवर्तते। सुपः इत्यस्यापि अनुवृत्तिर्भवति, प्रातिपदिकात् इत्यस्यापि अनुवृत्तिर्भवति। तेन किम् आयातं, तत्र अभिधानता व्यवस्था भवति। यस्य यस्य यथा यथा अभिधानं वर्तते तथा तादृशी व्यवस्था वर्तते। क्वचित् प्रातिपदिकस्य टेः प्राक् प्रत्ययः भवति, क्वचित् सुबन्तस्य टेः प्राक् प्रत्ययः भवति। यथा युष्मकाभिः अश्मकाभिः, अत्र तृतीयान्तात् अत्र प्रातिपदिकात् अत्र प्रत्ययः। एवं अत्र युष्मकाभिः अस्मकाभिः युष्मकासु अस्मकासु युवकयोः आवकयोः अत्र प्रातिपदिकस्य कार्यं वर्तते। त्वयका मयका त्वयकी मयकी इत्यत्र सुबन्तस्य विषये प्रवृत्तिर्भवति। एवं अकच प्रकरणे तुष्णीमः काम प्रत्ययो वक्तव्यः। किं तात्पर्यं भवति, स च भित्वाद् अन्त्यादचः परः भवति। क्षम्यतां, स च मित्वाद् अन्त्यात् अचः परः भवति। कः अत्र भवति अन्त्यात् अच परः? तो अत्र काम प्रत्ययः, काम प्रत्ययः मित् भवति, तर्हि अन्त्यात् अचः परः भवति। अकच प्रकरणे तुष्णीमः काम प्रत्ययः वक्तव्यः। स च मित्वात् अन्त्यात् अचः परः भवति। तुष्णीकामास्ते तुष्णीकाम तिष्ठति इति रूपेण तस्य प्रयोगः जायते। शीले को मनोपश्च वक्तव्यः। शील शब्दात् तुष्णीम शब्द यथा शील इति शब्देन सह भवति, तदात्र मकार लोपः भवति, क प्रत्ययः भवति। तो तुष्णीम शीलः इति तुष्णीकाः तिष्ठति इति भवति रूपम्। एवं तिङ्गश्च इति विषये कर्तव्यम्। अत्र प्रकृतेपि यद्यपि अभिसम्बन्धः वर्तते, किन्तु अत्रापि तथैव करणीयं भवति। तेन अत्र किं स्यात्, यदा करणीयं भवति इति भवान् वदति, तो अत्र किं करणीयं स्यात्, तदा उच्यते यत् अकच तत्र सच पित्वात् अचः परो भवति। तुष्णीकामास्ते अत्र पित्वात् परः तुष्णीकाम तिष्ठति, अत्रापि तथैव वर्तते। शीले कोमल शील शब्दात् यदा क प्रत्ययः तदा मकारस्य लोपः भवति। शीले अर्थात् शीले शब्दे परे तुष्णीम इत्यस्य मकारस्य लोपः भवति। तुष्णीम शीलः तुष्णीकः। तिङश्च इति प्रकृतम् अत्र सम्बध्यते। पचति की जलपता की एवं रूपेण अत्र तिङन्तादपि अयं प्रत्ययः संजातः इति वदति अत्र काशिकाकारः। एवमेव कस्यचिदा इति सूत्र विषयेपि चिन्तनमस्ति काशिकाकारस्य। सः कथयति ककारान्तस्य प्रातिपदिकस्य अकस्संयोगेन दकारादेशः भवति। चकारः संयोगार्थः वर्तते, सामर्थ्याच्च अव्ययग्रहणम् अनुवर्तते, न सर्वनामग्रहणं ककारान्तस्य सर्वनाम्नः असम्भवात्। ककारान्तात् सर्वनाम्नः कार्येण भवति। यथा दिक् धकित् हेरुक् हेरुक् हेरकुत् पृथक् पृथुक् पृथक् एवं एतस्य स्वरूपस्य भिन्नता आसीत्। तो इत्थम् अत्र कस्यचित् सूत्रे काशिकाकारः अत्र व्याख्यातवान्। वयं भाष्यदृष्ट्या किञ्चित् विचारं कुर्मः। भाष्यकारः कथयति किमयं सुबन्तस्य प्राक् टेर्भवतु आहुषित ज्ञा प्रातिपदिकस्य प्राक् भवति किम् एतस्य अर्थात् ज्ञा प्रातिपदिकात् इत्यस्य अत्र अनुवृत्तिर्विधेया अथवा सुपः इत्यस्य अनुवृत्तिर् अत्र सूत्रे विधेया इति प्रश्नः जागर्ति। एतद् विषये अत्र वदति भाष्यकारः। अत्र कथं सन्देहः भवति संजातः एतद् विषये इति स्पष्टतया उक्तं वर्तते यत् एतस्मात् सूत्रात् अयं प्रत्ययः। तर्हि कथं भवान् अत्र शङ्कते? उच्यते यदि सुबन्तस्य युष्मकाभिः अस्मकाभिः युष्मकासु अस्मकासु युवयोः इति स्थले अत्र कार्यं क्रियते अर्थात् प्रत्ययः क्रियते
तर्हि आवकयोः इति न सिद्ध्यति। आवकयोः इति न सिद्ध्यति। कथं न सिद्ध्यति? आवकयोः यतोहि आवयोः बनता यदा सिद्ध्यति तदा अकच प्रत्यय कृते सिद्धे आवकयोः इति जायते, तो इति न सिद्ध्यति। कथम्? अथ प्रातिपदिकस्य भवति यदा त्वयका मयका त्वयकी मयकी इत्यत्र प्रातिपदिकात् विषय भवति। अतः किं करणीयम्? अतः सुबन्तस्य यदा सुबन्तस्य इति उच्यते तदा युष्मकाभिः अस्मकाभिः युष्मकासु अस्मकासु अत्र युवकयोः आवकयोः एवं रूपेण अत्र का प्रत्ययः भवति प्रातिपदिकात्। तदा उच्यते अनोकार सकार भकारादाविति वक्तव्यम् इति वार्तिकम्। अनोकार सकार भकार अन्यत्र तो एवं रूपेण अनोकार सकार भकाराः दाप इति वक्तव्यम् इति अत्र वदति। अर्थात् प्रातिपदिकात् प्राक्टेः अकच प्रभवति सुबन्तात् प्राक्टेः इत्येवं प्राक्टेः इत्यस्य अनन्तरात् शक्यते विशेषस्य अवस्थापयितुम् इति तात्पर्यम्। एवं अत्र तत्सम्बन्धोऽपि भवति। अग्रे तावत् सूत्रकारः क्षम्यतां भाष्यकारः यद् ग्रन्थं व्याख्याति तद्विषये अत्र कथनं वर्तते वार्तिककारस्य। अकच प्रकरणे तूष्णीमः काम, यदा अकच प्रकरणे तूष्णीमि शब्दस्य प्रयोगः भवति तर्हि तत्रापि अत्र काम प्रत्ययः इति जायते, तेन तूष्णीमः कामिति प्रयोगः अत्र सिद्ध्यति। एवम् अग्रेपि विचारः प्रवर्तते यत् शीले एवं क्षम्यताम् आसितव्यं किल तूष्णीकाम् एतत् पश्यत चिन्तितम्। अत्र मिर्चोन्त्यात् परः इति सूत्रात् अत्र व्यवस्था अत्र काम प्रत्ययः भवति। अज्ञाताद्यर्थ विवक्षायां तूष्णीम् इत्येव भवति। यदा अर्थ अपरिज्ञातः भवति तदा तूष्णीम् इत्येव प्रयोगः जायते। अग्रे कथयति शीले को मरो पश्चात्, शीले शब्दे परे तूष्णीं घटकस्य मकारस्य लोपः भवति, तेन तूष्णीं शीलः तूष्णीकाः। तत्र अग्रे उच्यते यत् शीले शब्दे परे तूष्णीमिति मकारस्य लोपः भवति, तेन तूष्णीकाः तूष्णीं शीलः तूष्णीकाः एवं रूपेण अत्र एतस्य प्रयोगः भवति। अग्रे तत्र इह भिनत्ति छिन्नत्ति इति एवं कृते अत्र श्नं प्राप्नोति। रूपं यद् वर्तते तस्य अन्यत्र यत् स्वरूपं वर्तते तो एवं इह भिनत्ति छिन्नत्ति श्नमि कृतेपि शप् प्राप्नोति। बहुकृतं बहुभुक्तं बहुपीतं बहुच कृतेपि इति कल्पादयः प्राप्नुवन्ति। एवं उच्चकैः नीचकैः अकृत अकचि वृते तकावयः अपि तत्र पठ्यन्ते, तत्रापि नीचैः वक्तव्यम्। प्रश्नः भवति ननु च श्नं बहुच अकचः अपवादास्ते बाधकाः भविष्यन्ति। अर्थात् श्नं प्रत्ययः बहुच प्रत्ययः अकच प्रत्ययः एते प्रत्ययाः सामान्य प्रत्ययानाम् अपवादाः वर्तन्ते। तो अपवादाः एते बाधकाः भविष्यन्ति, तान् प्रबाध्य एते प्रत्ययाः स्युः स्वविषये इति कथनस्य आशयः। तत्र उच्यते श्नं बहुच अकच एते प्रत्ययाः नानादेशत्वात्
उत्सर्ग प्रतिषेध, उत्सर्ग से प्रतिषेधं कुर्वन्ति। श्नम का अक्षु नाना देशत्वात् उत्सर्ग से प्रतिषेधो वक्तव्यः। समान देशैः अपवादै उत्सर्गाणां बाधनं भवति। समान देशादि यस्मिन् देशे उत्सर्गशास्त्रं तस्मिन् देशे अपवादशास्त्रं भवतु। तो समान देशे अपवादैः उत्सर्गाणां बाधनं भवति, नाना देशत्वात् न प्राप्नोति। तदा उच्यते कविधेः तमादयः पूर्व विप्रतिषिद्धम्। अर्थात क प्रत्ययस्य विधान प्रसंगे ये तमादयः आदेशाः वर्तन्ते पुरुषैः अपि धारयन्ते, ते आदेशाः न कथमपि पालनीयाः। यतोहि किं कथं न पालनीयाः एते इति प्रश्नः जागर्ति। तदा उच्यते कविधेः तमादयः भवन्ति पूर्वप्रतिषेधे। यदा कविधि क्रियते तकविधेः तमादयः, तम प्रत्ययः, त्रप प्रत्ययः, कल्प प्रत्ययः, देशीय प्रत्यय, इष्ठन् प्रत्यय, ईसुन् प्रत्यय सर्वे प्राप्नुवन्ति इति आशयः। कविधेः अवकाशः भवति कुत्सादीनां वचनं प्रकर्षस्य अवचनं पटुकः मृदुकः इति भवति। एवं अग्रे तावत् उच्यते कविधेः तमादाय पूर्वप्रतिषिद्धं कविधेः तमादयः भवन्ति पूर्वप्रतिषेधेन। तत्र कवादयः विषयो कविधेः अवकाशः कुत्सादीनां वचनं प्रकर्षस्य अवचनं पटुकः मृदुकः इति प्रयोगः भवति क प्रत्ययान्तः। तमादीनाम् अवकाशः प्रकर्षस्य वचनं कुत्सादीनां वचनं पटुतरः पटुतमः एवं वर्तते। उभय वचने उभयं प्राप्नोति, बहुतर्कः बहुपटुकः उभयत्र भवति। एतदपि तत्र चिन्तनम् अजायते। एतद्विषये अत्र वार्तिककारः कथयति कदाचित् छिन्नकतरादयः, कदाचित् छिन्नकतरादयः भवन्ति विप्रतिषेधेन। छिन्नकतरं छिन्नकतमम् अर्थात अत्र कतर शब्दः कथम शब्दः एतस्य अत्र सम्बन्धः स्यात्। तदा उच्यते अत्र कथं भवति अत्र तरप् प्रत्ययः। तो उच्यते अत्र अनत्यन्तगतौ क्तात् इति सूत्रेण अत्र स्यात् कन् प्रत्ययः। कन् प्रत्यये कृते तरप् प्रत्ययः भवति। अग्रे तावत् वार्तिककारः वार्तिकं पठति एकदेशि प्रधानश्च समासः। अत्र एकदेशि प्रधानः समासः भवति कविधेर्भवति विप्रति पूर्वप्रतिषेधेन। एवं इत्थम् अत्र चिन्तितं वर्तते। अकच एकदेशि प्रधानः समासस्य कविधे भवति पूर्वप्रतिषेधेन। अर्धपिपीलिका अर्धकोशात् तत्कोशात् तकिका इत्यत्र दीक्षांत समारोह संपद्यते। भाष्यकारः अत्र कथयति भवतः ये दोषाः अत्र उद्भाविताः ते दोषाः अत्र न भवन्ति। उत्तरपद प्रधानश्च संज्ञायां कन् विध्यर्थम्। अत्र एतस्मिन् विषये अत्र विचारितं वर्तते यत् उत्तरपदात् प्रधानस्य संज्ञायां कर्म विध्यर्थम्। उत्तर पदार्थस्य यत्र प्राधान्यं तत्र संज्ञा विषये कन् प्रत्ययस्य विधि भवति। उत्तर पदार्थ प्रधानश्च समासः भवति पूर्वप्रतिषेधेन। किं प्रयोजनं? संज्ञायां कन् विध्यर्थं, कन् प्रत्ययस्य विधानार्थं। यथा संज्ञायां कन् यथा स्यात् नवग्रामकं नवराष्ट्रकम् एवं रूपेण प्रयोगः भवति समेषां तेषां तत्र। एतत् अत्र चिन्तितम्। उत्तर पदार्थ प्रधान संज्ञायां कर्म विध्यर्थम् उत्तर पद प्रधानश्च समासः भवति। किं कथं भवति? पूर्व प्रतिषेधेन। अर्थात परत्वस्य या बाधका तस्य अयं बाधकः भवति, पूर्व प्रतिषेधेन कार्यं करोति, न तु पर प्रतिषेधेन। संज्ञायां कर्म विध्यर्थं संज्ञायां कन् यथा स्यात् नवग्रामकं। तो एवं रूपेण एतस्यापि चिन्तनम् अत्र कृतं वर्तते। कदाचित् द्वन्द्वः,
अर्थात कदाचित द्वंद्वः कविधेः प्राप्नोति। तो एवं अत्र चिन्तितमस्ति। तो अत्र नवग्रामक इत्यत्र समासात् संज्ञायां कनि इति कुत्सायाम् अत्र ह्रस्वत्वे कनि सति आदिदात्तं भवति। पूर्वं तु कनि सति पश्चात् समासे क्रियमाणे अन्तोदात्तत्व प्रसंगः इत्यादि नित्यसूत्रेण अत्र अन्तोदात्तता सिद्ध्यति। अत्र संज्ञाः कुशनादि हेतुकाः विषय भावेन अस्ति। सामानाधिकरण्यं च पदयोः क्रियते इति युगपत् कार्यद्वय प्रसंगात् अत्र विपरिषेधः एवं रूपेण कल्पनीयः इति उक्तम्। तो एवं एतद् विषये अत्र चिन्तितं। कदाचित् द्वन्द्वः इति वार्तिकं, कदाचित् द्वन्द्वः अपि अत्र गृह्यते। कविधेर्भवति इत्यत्र तो एवं अत्र सम्यक्तया विचारः एतत् सूत्रविषये सञ्जातः। अतः अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।